अस्य श्रीसप्तशतीरहस्यत्रयस्य नारायणऋषिः अनुष्टुप्छन्दः महाकाली महालक्ष्मी महासरस्वत्यो देवताः यथोक्तफलावाप्त्यर्थं जपे विनियोगः राजोवाच भगवन्नवता रामे चण्डिकायास्त्वयोदिताः एतेषां प्रकृतिं ब्रह्मन् प्रधानं वक्तुमर्हसि आराध्यं युन्मया देव्याः स्वरूपं येन च द्विजा विधिना ब्रूहि सफलं यथावत् प्रणतस्य मे ऋषिर्वाच इदं रहस्यं परममनाख्येयं प्रचक्षते भक्तोऽसीति न मे किञ्चित्तवा वाच्यं नराधिप सर्वस्याद्या महालक्ष्मीस्त्रिगुणा परमेश्वरी लक्ष्यालक्ष्यस्वरूपा सा व्याप्य कृत्स्नं व्यवस्थिता मातुलिङ्गं गदां खेटं च बिभ्रति नागं लिङ्गं च योनिञ्च बिभ्रति नृपमूर्धनि तप्त काञ्चन शून्यं तदखिलं स्वेन पूरयामास तेजसा शून्यं तदखिलं लोकं विलोक्य परमेश्वरी बभाररूपमपरं तमसा केवलेन हि सा भिन्नाञ्जनसङ्काशादमुष्ट्राङ्कितवरानना विशाललोचनारीभूवतनुमध्यमा खड्गपात्रशिरः केटैरलङ्कृतचतुर्भुजा कबन्धहारं शिरसा बिभ्राणा हि शिरः स्रजं सा, सा प्रोवाच महालक्ष्मीं तामसी प्रमदोत्तमा नामकर्म च मे मातर्देहि तुभ्यं नमो नमः तां प्रोवाच महालक्ष्मीस्तामसीं प्रमदोत्तमा ददामि तव नामानि यानि कर्माणि तानि ते महामाया महाकाले महामारी क्षुधा तृषा निद्रा तृष्णा चैकवीरा कालरात्रिर्दुरत्यया इमानि तव नामानि प्रतिपाद्यानि कर्मभिः येभिः कर्माणि ते ज्ञात्वा योधीते सुष्णुते सुखम् तामित्युक्त्वा महालक्ष्मी स्वरूपमपरं नृप सत्त्वाख्येनातिशुद्धेन गुणेनेन्दुप्रभं दधौ अक्षमालाङ्कुशधरा वीणा पुस्तकधारिणी सा बभूववर अनारी नामान्यस्यै च सा ददौ महाविद्यामहावाणी भारती वाक्सरस्वती आर्याब्राह्मे कामधेऽनुर्वेदगर्भाचधीश्वरी अथोवाच महालक्ष्मीर्महाकालीं सरस्वतीं युवां जनयतां देव्यौ मिथुने स्वानुरूपतः इत्युक्त्वा महा ते महालक्ष्मीः ससर्जमिथुनं स्वयं हिरण्यगर्भौ रुचिरौ स्त्रीपुंसौ कमलासनौ ब्रह्मन्विधे विरिञ्चेति धातरित्याहतं नरम् श्रीःपद्मे कमले लक्ष्मीत्याह माता च तां स्त्रियं भारती च मिथुने सृजतः सः एतयोरपि रूपाणि नामानि च वदामि ते नीलकण्ठं रक्तबाहुं श्वेताङ्गं चन्द्रशेखरं जनयामास पुरुषं महाकालीं सितां स्त्रियं सरुद्रः शङ्करस्थाणुः कपर्दी च त्रिलोचनः त्रयी विद्याकामधेनुः भाषा स्वराक्षरा सरस्वती स्त्रियं गौरीं कृष्णञ्च पुरुषं नृप जनयामासनामा नितयोरपि वदामि ते विष्णुः कृष्णोषीकेशो वासुदेवो जनार्दनः उमा गौरी सती चण्डी सुन्दरी सुभगाशिवा एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तोऽनुपश्यन्ति नेतरे तद्विदो जनाः ब्रह्मणे प्रददौ पत्नी महालक्ष्मीरन्द्रपत्रयीं रुद्राय गौरीं वरदा वासुदेवाय च श्रियं स्वरया सह सम्भूय विरिञ्चोण्डमजीजनत् विभेद भगवान रुद्रस्तौर सह वीर्यवान प्रधान कार्य जातम भून नृप महाभूतात्मक सर्व जगत्स्थावर जंगम संजहार जगत्सर्व सह महेश्वर महालक्ष्मी महाराज सर्वसत्वमयीश्वरी निराकारा चाकारा चा सब नाभिधान नामांतरे निरूप्यैषा नामना नाम्यन ना इति प्राधानिकं रहस्यं सम्पूर्णम्